तथा कृष्णावतारोत्सव संभ्रमो स्पृशन् मुदा विजेभ्यो इदमाप्लुतो अथैनमस्तौ दवधारि पौरुषं वरं नदाङ्गकृदधि कृताञ्जलिस्वरौजिषा भारतसूतिका गृहं विरोजयन्दं गदभिप्रभावविन् श्रीवसुदेव उवाच विदितोऽसि भवान् साक्षात् पुरुषप्रकृते परः केवलानुभवानन्दस्वरूपः सर्वबुद्धिदृक् स एव स्वप्रकृत्येदं सृष्ट्वाग्रे त्रिगुणात्मकं तदनुष्टं ह्यप्रविष्टप्रविष्टैव भाव्यसे मे विकृते भावास्तथा ते विकृतैः सह नानावीर्या पृथग्भूता विराजं जनयन्ति सन्निपत्य समुत्पाद्य दृश्यन्तेन गदा इव प्रागेव विद्यमानत्वान्न तेषामिह सम्भवा एवं भवान् बुद्ध्यनिमे लक्षणे ग्राह्यैर्गुणे सन्नपितल्गुणाग्रह अनावृतत्वाल् बहिरन्तरं नदय सर्वस्य सर्वात्मनात्मवस्तुना या आत्मनो दृश्यगुणेषु सन्निधिव्यवस्यते सव्यतिरेकतो बुधा विनानुवादं न जगन्मनीषितं सम्यक् यतस्त्यक्तमुपादतुर्पुमान् त्वत्तोऽस्ति जन्मस्य संयमान् विभो वदन्ति अनीहादगुणादविक्रियाल् त्वयीश्वरे ब्रह्मणो विरुध्यते त्वदाश्रयत्वाल् उपजद्यते सत्वं त्रिलोकस्थिते स्वमायया बिभर्षि शुक्लं खलु वर्णमात्मना सर्गाय रक्तं रजसोपबृंहितं कृष्णं च वर्णम्